नमते रुद्रमन्यबाहुदोदखवे नमः। बाहुभ्यां मदते नमः। जाति रुद्रशिवातनो रघोरा पापकासिने तया नस्तनवासन्तमया गिरिसन्ताभिजाकसिः जामि खुं गिरिसन्तस्ते बिभर्खस्तभे शिवाङ्गिरितर्ताङ्गुरुमाहि घोषीः पुरुखं जगता शिवेन वचसत्त्वा गिरिसाच्छावदामसे जतानः सर्वमिजगदक्षुघोषमनासतः अद्य वोचदधिवक्ता प्रथमो देव्यो विककः अहि च सर्वान् जम्बयन्त सर्वास्तजातो धन्योदराजीः पराशुवः असो जो साम्रो अरुण उत बभ्रुः सुमङ्गलः जे जैन गुरुद्रा अभितो दिक्षु श्रिताः सहस्रसौ वेखा गुहैढीमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उदेनङ्गोप अदृशन्नदिशन्नुदहाजः सरस्रो मृडादिनः नमस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अतो जे यस्य सत्त्वानुहन्तेभ्यो करन्नमः प्रमुचधनवनस्त्वमुभ्यो राज्ञोर्जम्म जास्यते हस्तैकव पराता भगवोप विचन्दनो कपर्दिनो विशल्यो बाणवाउत अनिसन्नशजायकव आपुरुषनिकङ्गतिः जाते हेतिर्विदुष्टमस्ते बभूवते धनुः ते अस्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परीते धनुवनो हेतिरस्मान् विनक्तु विश्वतः अतो जयकदिस्तवारे अस्मन्निधेयितं मः अवतत्य धनुष्वगुसहस्राक्षाशते कुदे निषेचशल्यानामुखाशिवो नः सुमना भव नमस्त आयुधाय तदा तिष्णवे उभभ्यं वदते नमो बाहुभ्यं तव धनवने मानो महन्तमतमानो रकं मानवक्रन्दमतमानवकृतं वा मानो वधिः वीधर्मोदमातरं मानप्रियतन्नो रुद्ररीरिकः ओमानतो गेतनीये मानायुगि मानो गोकुमानो अस्वेकु रीरिकः मानो वीरारुद्रभामिनो वतिर्हविग्मन्दः सद्वाहवामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमे वन्दना मृत्योर्मुक्षिमामृतातः मृत्युञ्जय महादेव त्राहि मां शरणागत जन्म मृत्यु जरा व्याधि पीडित।